ओम श्री परमात्मने नमः। अथ गीता ध्यानम्। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायत पत्रनेत्रा येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। भीष्मद्रोणतटजयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहन्ति कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवसज पाराशर्यवसः सरोजममलम् गीतार्थगन्धोत्कटम् नानाख्यानककेसरम् हरिकथा सम्बोधनाबोधितम् लोके सज्जनषट्पदैरहरः पेपीयमानम् मुदा भूयोत्पारदपङ्कजम् कलिमलप्रध्वंसिनः श्रेयसे मूकं करोति वाचालम् पङ्गुल्लङ्घयते गिरिं यत्कृपातमहौ वन्दे परमानन्दमाधवम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णो पदमवाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसा जलस्नानं दिने दिने सकृताङ्गीताम्बसी स्नानं संसारमलनाशनं गीता सुगीता कर्तव्या किमन्नैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्भाद्विनिसृतः भारतामृतसर्वस्वं भारतामृतसर्वस्वं विष्णोर्वक्त्रादिनिसृतं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावः दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दग्धः गीतामृतं महतो एकं शास्त्रं देवकी पुत्रम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं
यं ब्रह्मवरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनो यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीते अथ प्रथमोऽध्यायः अर्जुनविषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् योढन् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्चैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं योढान् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्ववीर्यवान् पुरुजेत् कुन्तिभोजश्च शैभ्यश्च नरपुङ्गवः युद्धामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमे तेषां फलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं गुरुरुद्धः पितामहः सिंहनादौ विनोद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्तः सशब्दो सुमलोऽभवत् ततः ततः श्वेतैर्यहैर्युक्ते महते स्यन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यौ शङ्कौ प्रदध्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्कं भीमकर्मरुकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषो मणिपुष्पकौ काश्यश्च परमेश्वासाः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथ्वीपते सौभद्रश्च महाबाहु शङ्खान् दद्मुः
पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयेत् नभश्च पृथिवीं चैव तुमलो विनुनादयन् अतौ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनरुद्धम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युता गाण्डीवं संसृते अस्तात् वक्षैव परिदह्यते न च शक्नोमवस्थातुं भ्रमति न क शक्नोमवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगाः सुखानि च तमेव अवस्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पुत्राः शाला सम्बन्धिनस्तथा एतान्न अन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतुः किन्मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः सज्जनार्दन पापमेवाश्रयेतस्मान् अद्वैतानाततायिनः तस्मान्नार्ह वयम् अन्तुः धार्तराष्ट्रान् स्वबन्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं नाज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यभिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः धर्मे नष्टे कुलं कृष्ण अधर्मो विभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलश्रियः स्त्रीषु दृष्टासु वार्ष्णेया जायते वर्णसङ्करः शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियः दोषैरेथैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवतीत्यानुशुश्रमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्ता राष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्तार्जुनः सङ्ख्ये रतोऽप्यस्थौ उपाविशत् विसृज्य सशरं चापं
शोकसंविघ्नमानसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैब्धम् मास्मगमः पार्थ नैतत्त्वय्युपपद्यते। क्षुद्रम् हृदय दौर्बल्यम् त्यक्तोत्थिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्सामि पूजार्हावरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष महेमपीह लोके। हत्वार्थकामास्तु गुरूनिहैव पुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतिद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः। यानेव अत्वा न जिजीविषामः स्तेव स्थिताः प्रमुखे धार्ता राष्ट्राः। कार्पण्यदोषो पहतः स्वभावः पृच्छामि त्वां धर्म सम्मूढचेताः। यच्छ्रेयस्यसि निश्चितं ब्रूहि तन्मे शिष्येस्तेऽहं शाधि मां त्वां प्रपन्नं। न हि प्रवक्ष्यामि मपानुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम्। अवाप्य भूमा वसपत्नरुमृद्धं राज्यं सुराणामपि चाधिपत्यं। सञ्जय उवाच एवमुक्त्वा ऋषिकेशन् गुडाकेशः परन्तप नयोत्सोहिति गोविन्दम् उक्त्वा तूष्णीमबभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः। श्रीभगवानुवाच अशोचनन्न शोचस्त्वं प्रज्ञावादांश भाषसे गतासून गतासूंश्च नानुशोचन्ति पण्डिताः। न त्वेवाहन्न जातु नासं न त्वं नेमे जनाधिपाः न चैवं न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारै यौवनञ्जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यते। मात्रा स्पर्शास्तु कौन्तेया शीतोष्णो सुखदुःखदाः आगमापायिनो नित्याः स्थान्तिस्थित्यक्ष्व भारत। यं हि न व्यतयन्ते ते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयो सत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं। विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य
तस्मादुद्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो उभौ तौ न विजानीतः नायम् अन्ति न अन्यते न जायते म्रियते वा कदाचित् नायं भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनमजमव्ययम् कथं सा पुरुषः पार्थ गङ्गातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवौ विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्योद्वदति तथैव चान्यः आश्चर्यवश्चैनमन्यः कृष्णोति श्रुत्वापेनं वेद नाच्चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वदर्पमपि चावेक्षा न वकम्पितुमर्हसि धर्माध्यायुध्याश्रयन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीश्रुदम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते भयाद्रणादु भरतम् मंस्यन्ते त्वां महारथाः येषाञ्च त्वं बहुमतः भूत्वा यास्यसि लाघवम् आवाच्च वादांश बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं न किम् अतो वा प्राप्स्यसे स्वर्गम् जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु
बुद्ध्ययुक्तो यया पार्थ कर्मबन्धं प्रयास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेहा कुरु नन्दन बहुशाखायनन्ताश्च बुद्धयो व्यवसायिना यामिमां पुष्पिता वाचां प्रवदन्त विपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानाः स्वर्गपराः जन्म कर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यं गतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मका बुद्धिः समाधानौ विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेमहात्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणः स विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धसिद्ध्यो समो भूत्वा समत्वयोग उच्यते दूरेण यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदम् श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितद्धिः किं प्रभाषेत किमासीतौ रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्नेवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्राभिस्नेहः तत्तत्प्राप्याशुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते छायम् ओमोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो हि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ते प्रसभं मनः तानि सर्वाणि संयम्य योक्तः सीतमत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः
कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः श्रुतिभ्रंशा श्रुतिभ्रंशात् बुद्धिः नाश स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यते रागद्वेषावियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवशैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतम् यन्मनो विधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्बसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमे यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः अपूर्यमाणम् अचलप्रतिष्ठम् अपूर्यमाणम् अचलप्रतिष्ठम् समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामयः प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा भ्रामिस्थितिः पार्थ नैना प्राप्य विमुह्यते स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिः मोहयसीव मे तदेकौ वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्तमया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनरम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातो तिष्ठत्य कर्मकृत् कार्यते यवशं कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य याहास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्इन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियः कर्मयोगम् असक्तः सविशिष्यते नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः यज्ञार्थकर्मणोऽन्यत्र लोकोऽयं न कर्म बन्धनः
तदर्थं कर्म कौन्तेय मुक्तः सङ्गः समाचर सह यज्ञाः प्रजाः सृष्टाः पुरोवाच प्रजापतिः अनेन प्रविश्वध्यम् एषा योऽस्तिष्ठ कामधुक् देवान् भयवतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोगान् इवो देवा दास्यन्ते यज्ञभाविताः तैर्ध प्रदायेभ्योः यो भुङ्क्तेस्तेन एव सः यज्ञविशिष्टाशिनः सन्तः मुच्यन्ते कर्म सर्वकिल्बिषैः भुञ्जते त्वगं पापाः ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भव विद्धि ब्रह्माक्षरसमुद्भवः ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्ययै यज्ञप्रतिष्ठितम् एवं प्रवर्तिनं चक्रं नानुवर्तेयति यति अयः अघायुरीन्द्रया रामः मोघं पार्थ स जीवति यस्मात् रतिरेवात् स्यात् आत्मतृप्तश्च मानवः आत्मन्नैव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्चन् कर्तुमर्हसे यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनाः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यम् वर्तहेव च कर्मणि यदि ह्यं न वर्तेयं जातु कर्मण्यतन्द्रितः ममावर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुर्मे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि मां प्रजाः सक्ताः कर्मण विद्वांसः यथा कुर्वन्ति भारत कुर्याद्विंसास्तथा सक्तः चिकीर्षिर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानं कर्म संगिनां जोषयेत् सर्वकर्माणि युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैकर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववेत्तु महाबाहो गुणकर्मविभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतैर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यासध्यात्मचेतसा निराशिर्निर्ममो भूत्वा युद्धस्व विगतज्वरः
एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः एत्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यते इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न तयोर्न तयोर्नवशमागच्छेत् तौ हस्या परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावः अर्जुन उवाच अथ केन प्रयुक्तोऽयम् पापं चरति पूरुषः अनिचन्नपि वार्ष्णेया बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एषः रजो गुणसमुद्भवः महाशनो महापाप्मा विद्धेन वैरिणम् धूमेनाव्रियते वह्निः यथार्थो दर्शमलेन च यत यत यतोल्बेनावृतो गर्भः तदा तेनेवमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणाः कामरूपेण कौन्तेय दुष्पूरेणालेन च इन्द्रियाणि मनोबुद्धिः अधिष्ठानमुच्यते अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनां तस्मात्त्विन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्नानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ चतुर्थोऽध्यायः दानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरीक्ष्वा विब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स हेवायं मया तेद्य योगः प्रोक्तपुरातनः भक्तोऽसि मे सखा चेति रहस्यं एतदुत्तमम् चातुर्वर्ण्यं मया सृष्टम् अपरं भवतो अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयं त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया
यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहो ज्ञानतपसा भूता मद्भावमागताः ये यथा यथा मां प्रपद्यन्ते तांस्तैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रिं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टा गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ते न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यम् गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तमाहुः पण्डितं बुधा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयाः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशिर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समं सिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य नानवस्थितचेतसः यज्ञयाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म अविः ब्रह्माग्नौ ब्राह्मणः कृतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वते श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्नेषु जुह्वते शब्दादीन विषयानन्या इन्द्रियाग्नेषु जुह्वते सर्वाणीन्द्रियाणि सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे योगाग्नौ जुह्वते ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायाय ज्ञानयज्ञाश्च यतयः संश्रिता व्रताः अपाने जुह्वते प्राणं
प्राणे पानं तपा तथा परे प्राणापानगतिवृत्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेष्यते यज्ञविदोः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो याति ब्रह्म सनातनम् नायल्लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुरु सत्तमः एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विद्दितान् सर्वान् एवं ज्ञात्वा विमोक्षसे श्रेयान् धर्ममयाद् यज्ञात् ज्ञानयज्ञः परन्तपा सर्वां कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानम् ज्ञानिनास्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोह एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मनन्यतो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव रुजिनं सत्यरिष्यसि यतैतांसि विघ्नोत् भस्मास्मात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मास्मात् कुरुते तथा न हि ज्ञानेन सदृशम् पवित्रामिह विद्यते तस्मैयं योगसंसिद्धः कालेनात्मनि विन्दते श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानल्लब्धा परां शान्तिम् अचिरेणाधिगच्छति आज्ञश्च श्रद्धदानश्च संशयात्मविनश्यति नायल्लोकोऽस्ति न परोः न सुखं संशयात्मनः योगः सन्न्यास्तकर्माणां ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबद्धन्ति धनञ्जय तस्माद् ज्ञानसम्भूतं कृतस्थं ज्ञानासिनात्मनः चित्तैनं संशयं योगम् अतितोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः ॐ श्रीपरमात्मने नमः अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेयेतयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच सन्न्यासं कर्मयोगश्च निःश्रेयेसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयस्य नित्यसन्न्यासी तयो न द्वेष्टि न काङ्क्षते निर्द्वन्द्वो महाबाहो सुखं बन्धात् प्रमृच्छते साङ्ख्ययोगो पृथग्बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितौ सम्यम् उभयोर्विन्दते फलम् यत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति न पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मजितेन्द्रियः सर्वभूतात्मा
कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्यत तत्त्ववितो पश्चन् शृण्वन् सृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् स्वशन् प्रलपन् विसृजन् गृह्णन् उन्विशन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त हि धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैरेन्द्रियैरपि योगिनः कर्म कुर्वन्ते सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् आयुक्तः कर्म कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहे नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अग्नेनावृतं ज्ञानम् अग्नेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञाने तु तदज्ञानं येषां नाशिनमात्मः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्ध्यायस्तदात्मानं तन्निष्ठात्मसत्परायणः तद्बुद्ध्यायस्तदात्मा तन्निष्ठा सत्परायणः गच्छन्त्या पुनरावृत्तिं नानतिर्धूषकल्मषाः विद्या विनयसम्पन्ने ब्राह्मणे गवि अस्तिनि शुनि चैव स्वपाके च पण्डिता समदर्शिनः इहैव तैर्जितः सर्गाः येषां साम्ये स्थितं मनः निर्धूषम् ईसमं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रवृष्टेत् प्रियं प्राप्य नोद्विजे तत्प्राप्य च प्रियं नोद्विजे तत्प्राप्य च प्रियां स्थिरबुद्धिसम्मूढाः ब्रह्मविद्ब्रह्मणि स्थितः बाह्ये स्पर्शेष्वसक्तात्मा विन्द्यत्तात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते इह स्पर्शजा भोगाः दुःखयोनय एव ते अध्यन्तवन्तः कौन्तेय न तेषु त्रमते बुधः शक्नोति एव यः सूढुं प्राक्ररीविमोक्षणात् कामक्रोधोद्भवं वेगं सयुक्तः स सुखी नरः योऽन्तसुखान्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषया क्षीणकल्मषः छिन्नद्वैतायतात्मानः सर्वभूतहिते रताः कामक्रोधो वियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणां वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुषैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः निर्मोक्षा परायणः विगतेच्छ भयो क्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरम्
सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलम् कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निर्विघ्नं चाक्रियः। यः सन्न्यासमिति प्राहुः योगन्तं विद्धि पाण्डव न ह्यन्यस्तसङ्कल्पः योगी भवति कश्चन। आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हीनेन्द्रियार्थेषु न कर्मस्वजनश्चते सर्वसङ्कल्पसन्न्यासी योगरूढास्तदोच्यते। उद्धरेदात्मनात्मानं नात्मानामवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरातात्मनास्तस्य यो येनात्मनैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेनात्मैव शत्रुवत् जितात्मानः प्रशान्तस्य परमात्मसमाहितः। शीतोष्णो सुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी समालोष्टाश्मना काञ्चनाः। सुहृनिद्रायुदासीन मध्यस्तद्वेषबन्धुषु सुहृन्निद्रायुर्दासीनां मध्यस्थद्वेश्च बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत ततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरः परिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युचित्रं नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्वास्मने युञ्जात् योगात्मा विशुद्धये। समं कायशिरो ग्रीवं धारयन्नचलं स्थिराः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः चारुरते स्थितः मनः संयममच्चित्तः युक्त आसीत मत्परः। युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधि गच्छति। नात्यश्नुतस्थु योगास्ति न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य जागृतो नैव अर्जुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्ता स्वप्नावबोधस्य योगो भवति दुःखः। यदा विनयितं चित्तम् आत्मन्नेवातिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते। तदा यथा दीपो निवातस्थो नेङ्गते सोपमा श्रुतः योगिनो यतचित्तस्य युञ्जतो योगमात्मनः। यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्टते। सुखमात्यन्तिकं यत्
बुद्धिग्राह्यमतीन्द्रियं यत् वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यल्लब्धो चापरं लाभं मन्यते नाधिकं तथा यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या सुखं तं तं विद्या दुःखसुखं योगं तं विद्या दुःखसुखं योगं वियोगं योगसंज्ञितं स निश्चयेन युक्तव्यः योगो निर्विण्णचेतसः सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनस्सैवेन्द्रियग्रामं विनियम्य समन्ततः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्येत् आत्मन्नेव वशं नयेत् प्रशान्तमनसां ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानां सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्यानां प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमं मतः अर्जुन उवाच योऽयं योगस्तया प्रोक्तः साम्येन मधुसूदन एतस्यां हन्न पश्यामि चञ्चलत्वा स्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाथे बलवदृढं तस्यां निग्रहं मन्ये वायोरीव स दुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च दुर्गृह्यते असंयुतात्मना योगः दुष्पापाहिति मे मति पश्चात्मनतुतो यतता शक्यो वाप्तुमुपायतः हयते श्रद्धयोपेतः योगाच्छलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्छिन्नो भयविभ्रमः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पते एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेत्ता नाह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृतः कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्याकृतं लोकान् श्रुत्वा शाश्वती समाः शुचिनां सेमतां गेहे योगभ्रष्टो विचायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्बलतरं लोके जन्म यदि दृशम् तत्रं तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः
संसिद्धं कुरु नन्दन पूर्वाभ्यासेन तेनैव क्रियते यवशोऽपि सः जिज्ञासुरपि योगस्य ब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगि संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो याति पराङ्गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्योश्चाधिको योगी कर्मिभ्याश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ॐ श्री तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं